सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। किञ्चन मरुस्थलं यात्रिकाणां किञ्चन दलं तत् अतिक्रामत् आसीत्। तस्मिन् मरुस्थले जलं भोजनम् इत्यादिकं किमपि न आसीत् तस्य दलस्य सदस्यानां निकटे। यात्रायां ते एकस्मिन् स्थाने वृक्षान् दृष्टवन्तः। नितरां श्रान्ताः ते विश्रान्तिं स्वीकर्तुं तत्र गतवन्तः। तत्र एकस्मिन् वृक्षे बहूनि फलानि आसन्। सर्वे अपि दलसदस्याः तानि प्राप्तुम् उत्सुकाः अभवन्। सर्वे अपि तं वृक्षं प्रति धावितवन्तः। तदा दलनायकः तान् सर्वान् निरुन्धन् उक्तवान्, यदि एतानि फलानि उपयोगयोग्यानि स्युः तर्हि इतः पूर्वम् एतेन मार्गेण गताः जनाः एतानि खादितवन्तः स्युः। तदा तु अत्र फलानि न भवेयुः, यतः फलानि समाप्तानि अभविष्यन्। इदानीं तु अत्र बहूनि फलानि दृश्यन्ते। मम तु भाति यत् एतानि खादनयोग्यानि न स्युः इति। अतः आदौ एतेषाम् उपयोगितायाः परीक्षणं वरम्, अन्यथा वयं सङ्कटे पतिताः भवेम इति। परीक्षणं यदा कृतं तदा तैः ज्ञातं यत् फलानि विषयुक्तानि इति। ततः ते तानि फलानि अखादित्वा गतवन्तः। एवं प्रकारेण दलनायकस्य योग्यताकारणतः दलस्य रक्षणं जातम्। अतः अस्माभिः अनायासेन प्राप्तस्य वस्तुनः उपयोगितायाः परीक्षणं कृत्वा एव उपयोगः करणीयः भवति। नो चेत् वयं कदाचित् समस्याग्रस्ताः भवितुम् अर्हेम।